मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज
मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि
मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज
मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि। मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि।
मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज
मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि
मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायतनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलम् मङ्गलं गरुडध्वज
मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि मङ्गलं भगवान् विष्णुर्मङ्गलं मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षो सर्वमङ्गलायत्तनो हरि